तुष्ट्यै सदा भगवतश्चरणारविन्दद्वन्द्वावलम्बविभवं तव मेद्य देहि। स्तुत्यै मुकुन्द सुगुणार्णवसर्वभोग्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। श्रीतापनीयविदितात्ममहाप्रभाव लक्ष्मीसमेत चतुराननरुद्रमुख्यैः संसेव्यमानचरणाम्बुज भक्तभोग्या श्रीलक्ष्मीनृसिंह मम देहि करावलम्बम्। यद्वत्ससाधुपठितं कथयेति पुत्रं पृच्छत्यहो पितरि नाम गुणानुवादः विष्णोरिति प्रतिवदन्तमपालयस्त्वं लक्ष्मीनृसिंह मम देहि करावलम्बम्। सन्दीपिताग्निविनिपातितदैत्यडिम्भ संरक्षणाय विनिवर्तितवह्निशक्ते भक्ताय दारुपरिकल्पितपद्मतल्पा लक्ष्मीनृसिंह मम देहि करावलम्बम्। प्रह्लादनाशपरिचोदितसर्पजात चूडामणिप्रवरदन्तविनाशहेतो स्मृत्या तवैव न विवेदतनुं सुभक्तः लक्ष्मीनृसिंह मम देहि करावलम्बम्। सूदादिदत्तविषपानसमानकालनामामृतेन परिपालितदैत्यपुत्र प्रह्लाददेहपरिरक्षणजागरूक लक्ष्मीनृसिंह मम देहि करावलम्बम्। संमृष्टदैत्यपरिचोदितदिग्गजादि दन्तादिनाशपरितोषितभक्तडिम्भ भक्ताभिपालनविचित्रविशेषदीक्ष लक्ष्मीनृसिंह मम देहि करावलम्बम्। शैलाग्रभागपतमानहिरण्यडिम्भ संरक्षणाय मृदुभूतधराधिनाथ दैत्येन्द्रपुत्रहृदयासनमङ्गलाङ्ग लक्ष्मीनृसिंह मम देहि करावलम्बम्। विष्णुप्रभावपरिकीर्तनबद्धवैर दैत्येन्द्रबद्धशिशुबन्धन मोक्षहेतो क्षिप्तोर्णवे तटमगात् कृपया तवैव लक्ष्मीनृसिंह मम देहि करावलम्बम्। सर्वेष्वसौ वसति सर्वशरीरविष्णुः पृष्टस्त्वया विदित एव पुराप्यनन्तः इत्युक्तवन्तमसुरात् परिरक्षसि स्म लक्ष्मीनृसिंह मम देहि करावलम्बम्। भक्तस्य दानवशिशोः वचनं च सत्यं कर्तुं तदा मुनिगणस्य समक्षमेव स्तम्भावतीर्ण दितिपुत्रविनाशकारिन् लक्ष्मीनृसिंह मम देहि करावलम्बम्। सन्दीपिताग्निपरिवेष्टितकाष्ठमध्यं सम्प्रापितां यतितनुं त्वयसापि बद्धां संरक्षसि स्म शरणागतशङ्करस्त्वं लक्ष्मीनृसिंह मम देहि करावलम्बम्। उत्तारणं कलियुगे त्विति तापनीय श्रुत्युक्त एव गरुडाद्रिबिले नृसिंहः आविर्बभूविध जगद्भरणाय यस्त्वं लक्ष्मीनृसिंह मम देहि करावलम्बम्। काले कलौ तु जगतां परिपालनाय स्वाराधकान् यतिवरान् परिगृह्य भक्तान् ग्रामेषु सञ्चरसि भक्तिपराशयज्ञैः लक्ष्मीनृसिंह। मम देहि करावलम्बम्। शन्नो भवत्विति नृसिंहकरावलम्बस्तोत्रं चकार निगमान्तगुरुर्यतीन्द्रः। सर्वस्य पुत्रधनधान्यसमृद्धिसिद्ध्यै दद्यात् रमानरहरिस्वकरावलम्बम्। तुष्ट्यै सदा भगवतश्चरणारविन्दद्वन्द्वावलम्बविभवं तव मेद्य देहि। स्तुत्यै मुकुन्द सुगुणार्णव सर्वभोग्य लक्ष्मीनृसिंह मम देहि Hiranyakashipu was श्रीतापनीय विदितात्म महाप्रभाव लक्ष्मी समेत चतुराननरुद्रमुख्यैः संसेव्यमान चरणाम्बुज भक्तभोग्य श्रीलक्ष्मीनृसिंह मम देहि करावलम्बम्। यद्वत्स साधु पठितं कथयेति पुत्रं पृच्छत्यहो पितरि नाम गुणानुवादः। विष्णोरिति प्रतिवदन्तमपालयस्त्वं लक्ष्मीनृसिंह मम देहि करावलम्बम्। सन्दीपिता।